जाग्रतः जाग्रतो दूरं दूरं जाग्रतो जाग्रतो दूरं दूरमुदयत्युदयते दूरं दूरमुदयते उदयति दैवं दैवमुदयत्युदयति दैवं उदयतेत्युदयते दैवं तत्तदैवं दैवं तथा तदु सुप्तस्य सुप्तस्य तत्तदु सुप्तस्य सुप्तस्य तथा तथा सुप्तस्य सुप्तस्य तथा तथैवैव तथा तथैव एव इत्येत्येवैवैते एतीत्येति दूरङ्गमं ज्योतिखां ज्योतिखां दूरङ्गमं दूरङ्गं ज्योतिखां दूरङ्गममिति दूरं गमं ज्योतिखां ज्योतिर्ज्योतिर्ज्योतिखां ज्योतिखां ज्योतिः ज्योतिरेकमेकं ज्योतिर्ज्योतिरेकं एकं तत्तदेकमेकं तथा तन्मे मे तन्मे मे मनो मनो मे मनः मनः शिवसङ्कल्पो शिवसङ्कल्पं मनो मनः शिवसङ्कल्पं शिवसङ्कल्पमस्तु शिवसङ्कल्पगो शिवसङ्कल्पमस्तु शिवसङ्कल्पमिति शिवसङ्कल्पम् अस्ति विद्यस्तु येन कर्माणि